गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः। मम पुत्रस्य बुद्धि देहि देहि फट्।
गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धि देहि देहि फट्। गं गणपतये नमः
मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः देहि देहि फट्। गं गणपतये नमः मम पुत्रस्य बुद्धिः